గురుభ్యో నమః. కనకధారా స్తోత్రము. వందే వందారుమందారమిందిరానందకందళం అమందానందసందోహబంధురం సింధురాననం అంగం హరేః పులకభూషణమాశ్రయంతి భృంగాంగనేవ ముకుళాభరణం తమాలం అంగీకృతాఖిలవిభూతిరపాంగలీలా మాంగళ్యదాస్తు మమ మంగళదేవతాయాः. ముగ్ధా ముహుర్విదధతి వదనే మురారేః ప్రేమత్రపా ప్రణిహితాని గతాగతాని మాలాదృశోర్మధుకరీవ మహోత్పలేయా सा मे श्रियं दिशतु सागरसम्भवायाः. विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः. आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनं गतन्त्रम् आकेकरस्थितकनीनिकपद्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः. कालाम्बुदाळिललितोरसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः. भद्राणि मे दिशतु भार्गवनन्दनायाः. बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति. कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः. प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाधिनि मन्मथेन मय्यापतेत्तदिह मन्दरमीक्षणार्धम् मन्दालसञ्चमकरालयकन्यकायाः. दद्याद्दयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गसि सौविषण्णे. दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः. इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते. दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करविष्टरायाः. गीर्देवतेति गरुडध्वजसुन्दरीति शैकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै. श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै. रत्यै नमोऽस्तु रमणीयगुणार्णवायै. शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै. पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै. नमोऽस्तु नाळीकनिभाननायै. नमोऽस्तु दुग्धोदधिजन्मभूम्यै. नमोऽस्तु सोमामृतसोदरायै. नमोऽस्तु नारायणवल्लभायै. नमोऽस्तु हेमाम्बुजपीठिकायै. नमोऽस्तु भूमण्डलनायिकायै. नमोऽस्तु देवादिदयापरायै. नमोऽस्तु शर्ङ्गायुधवल्लभायै. नमोऽस्तु देव्यै भृगुनन्दनायै.
नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दनात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वीक्षितानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्हस्तिभिः कनककुम्भमुखावसृष्ट सर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकुत्रिमं दयायाः बिल्वाटवीमध्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्भोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनपाणिना ललाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरं घृणाते धनिकद्वारनिवासदुःखदोग्ध्रीम् अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिरमूभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयाः सुवर्णधारास्तोत्रं यश्चङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठे नित्यं स कुबेरसमो भवेत् इति श्रीमच्छङ्करभगवत्कृतं कनकधारास्तोत्रं सम्पूर्णं शुभम्।